लीलाभाः सत्यमहमा तस्याः शिखाया मध्ये परमात्मानस्तः स ब्रह्मश्रेन्द्रस्तोक्षरपरस्परात् ॐ ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ नमः अन्तशरदोदेशु कहायां विश्वमोदशो वैयज्ञत्वा तस्मं विष्णुस्तं ब्रह्मत्वं प्रजापतिः तदा वावो ज्योतिर्भूर्भवस्तवरो नमो ब्रह्मस्मै अस्मदम्बोदराय गन्धाय विद्धामिनाशिने चोहताय श्री वरदमूर्तये नमो नमः अस्मिन् महागणापते महामेधो प्रमन्त्रपुष्पमर्पयामि प्रदक्षिणमस्कारां हम्पयित्वायानि कार्यमावानि जन्मान्तरगतानि च तालिदावदक्षन्त्यं वृक्षं पदे पदे आवोहं कर्माहं कामात्माहं भवः राहिमान् कृपयादि भृङ्गाकवत्सर अन्यथा शरणहस्मात्कारुण्यभावेन रक्षरक्षकरवाञ्छने चापलाभ्यां विरेक्तां पुनःपूजनं च करिष्ये चित्रमाच्छादयामि चापलाभ्यां विरेक्त्वा विघ्नेश्वरस्वां देवताभ्यो नमः चापलाभ्यां विरयामि आशास्ते मनसो आयुराशास्ते यास्तमाशास्ते पश्यामाशास्ते उत्तरां देवीत्यामाशास्ते भूयो विष्णुमाशास्ते दिव्यधामाशास्ते विश्वप्रियमाशास्ते ग्रहविशाशास्ते तस्याकृध्यान तस्मै देवानां देवो देवेभ्यो वन्दे वयमग्नेर्वारुषाः विष्णुञ्च अविद्यानमो देवेभ्यः चामराभ्यां विरयां मृत्युं ग्रहयामि कृष्णायामि आङ्गकृष्णान् सर्वात्मकः परं श्रीविघ्नेश्वरावतारमस्तु यस्मृत्यासनामोऽन्तः पूजाक्रियादिषु अपूर्णतां यहत्यवृत्तिर्मच्छिदं मन्त्रहीनं क्रियाहीनं मंत्रहीनं भक्तिहीनं क्रियाहीनं जनादिव यत्पूजितं मयादेव परिपूर्णं तदस्तुते अनया ध्यान आवाहन विजयगणपति देवता षोडश उपचार पूजनेन भगवान् सर्वात्मकः सर्वं श्री विजयगणपति देवता दिव्य चरणार अरविन्दार्पणमस्तु शरणं श्री विघ्नेश्वरार्पणमस्तु नमः विघ्नान् नाशयमे सर्वान् नाशाय उपस्थितां प्रभु भक्त प्रसादेन सर्वाणि कार्याणि इह करोमि अहं शत्रूणां बुद्धिनाशोऽस्तु मित्राणाम् अभयं कुरु इति विज्ञाप्य देवेश प्रणम्य च पुनः प्रणमस्कारामयामि नमस्करोमि देवो